प्रारम्भं करोतु। वक्रतुण्ड महाकाय सूर्यकोटि समप्रभ निर्विघ्नं कुरु मे देव सर्वकार्येषु सर्वदा सरस्वती नमस्तुभ्यं वरदे कामरूपिणि विद्यारम्भ करिष्यामि सिद्धिर्भवतु मे सदा गुरुर्ब्रह्मा गुरुर्विष्णु गुरुर्देवो महेश्वर गुरुर्साक्षात् परब्रह्म तस्मै श्री गुरवे नमः पठामि संस्कृतं नित्यं वदामि संस्कृतं सदा ध्यायामि संस्कृतं सम्यक् वन्दे संस्कृतमातरम् ॐ सहनावतु सहनो भुनक्तु सह वीर्यङ्करवावहै तेजस्विनावधीतमस्तु मा विद्विषावहै ॐ शान्ति शान्ति शान्तिः। धन्यवादः महोदय। महोदय अग्रिम मंगलवासरे अहं प्रार्थना करोमि। अस्तु महोदय। दृश्यते वा सुभाषितम्? आं महोदय। शैले शैले न माणिक्यं मौक्तिकं न गजे गजे सज्जना न हि सर्वत्र चन्दनं न वने वने। पुनरेकवारं पठामः। शैले शैले न माणिक्यं मौक्तिकं न गजे गजे सज्जना न हि सर्वत्र चन्दनं न वने वने। कोऽपि अर्थं वक्तुम् इच्छति वा? नहीं। No. I can try but in English. आङ्ग्लभाषायामेव वदतु, चिन्ता नास्ति। Okay. I believe it says shaile. Shaile is like stones. Not all stones are manikyams. So manikyam is a precious stone. I don't know what is mautikam. Something Pearl. to say that it. Pearl. I'm sorry? Pearl? Mautikam na gaje gaje. Gaja is elephant, right? How is pearl related to gaja? Anybody else would like to try? Yes, I will. Shaile shaile na marikyam moktikam na gaje gaje. Here shaile is a mountain. Every mountain does not has the manikyam, the precious stone manikya. Similarly, every elephant does not have the gajamukta, that is a very auspicious gaja is said to have. Sanjana nahi sajjana nahi sarvatra chandanam na vane vane.
Yeah, that is clear. Sarvatra Sajjan Purusha. We cannot find Sajjan Purusha everywhere. They are also rare. And Vane, every forest does not have the Chandana, the precious tree. I think a little bit I could do. You did good. Yeah, you've done well. अत्र शैले शैले प्रत्येकं प्रत्येके पर्वते in each parvata, in each mountain, it is not possible to find Manikya. Manikya is the precious stone, as Rita Mahodaya said. Then Mauktikam na gaje gaje. तत्र कविसमयः अस्ति गजाः गजानां गण्डस्थले, that forehead is there, no? तत्र मौक्तिकं भवति इति कवयः वदन्ति. किन्तु अस्मिन् सुभाषिते एवं कविः वदति, प्रत्येकं गजे मौक्तिकं प्राप्तुं न शक्यते. तदनन्तरं सज्जनाः न हि सर्वत्र लभन्ते. सज्जनानां द्रष्टुं सर्वत्र न सुलभम्. तदनन्तरं चन्दनं न वने वने. प्रत्येकं वने चन्दनवृक्षं द्रष्टुं न शक्यते. अवगतम्? Can you please repeat that Mauktikam? Mauktikam in tatra gajaः सन्ति किल, तेषां गण्डस्थले, the forehead, मौक्तिकाः भवन्ति इति कवयः वदन्ति. The poets say the elephants have a mauktika, that pearl, in their forehead. So pearl in the forehead. Okay. Then अत्र क्रियापदं किम् इति वक्तुं शक्यते वा? Bhavati. सम्यक्. क्रियापदं कुत्र स्थापनीयम्? शैले शैले न माणिक्यं भवति. Like that. आम् आम्, तस्य अर्थः अत्र भवति इति क्रियापदं, इट् इस् अध्याहृतम्. अध्याहृतम् इत्युक्ते इट् इस् understood, Implied. Yeah. implied. It is not written, but we understand that shaile shaile na manikyam na bhavati. Gaje gaje mauktikam na bhavati. Sajjanaah sarvatra na hi bhavanti. किमर्थं भवन्ति तत्र? सज्जनाः इति बहुवचनम्. अतः तदनन्तरं वने वने चन्दनं न अस्ति, न भवति. Why there is no visarga at the end of sajjana? तत्र व्याकरणमस्ति, तद् अनन्तरं पश्यामः. अत्र क्रियापदमस्ति भवति इति किल. किं भवति अथवा किं न भवति? माणिक्यं न माणिक्यं न भवति. माणिक्यं कुत्र न भवति?
माणिकं शैले शैले न भवति। शैले माणिक्यं शैले शैले न न भवति। भवति अथवा शैले न भवति, पुनः कुत्र न भवति, शैले शैले माणिक्यं न भवति। न भवति एवमेव गजे तत्रापि एवमेव कुर्वन्तु। I didn't get the meaning of Mauktikam. Please repeat it for me. Pearl. Pearl. Pearl, Muttu And in it Kannada. is- Muttu. Huh? In Kannada they say Muttu. Oh, Muttu. Hmm. So, in the forehead of elephants, they have this. Yes. The poets say, we don't know, but poets they imagine so many things. No? Yeah. Okay. I see. अपारे काव्य संसारे कविरेकः प्रजापतिः. In Kavya, in the world of in the ocean of Kavya, Kavihi Prajapatihi. the king. Yep. So the poets have a right to imagine whatever they want. Yeah. Okay. अस्तु. अत्र मौक्तिकं न गजे गजे तत्र कथं भवति? कुत्र अस्ति? मौक्तिकं कुत्र अस्ति? मौक्तिकं कुत्र भवति? प्रथमं कुत्र न भवति, मौक्तिके गजे न भवति। एकनिमिषं. प्रथमं क्रियापदं किम् इति वक्तव्यं, तदनन्तरं प्रश्ननिर्माणं कर्तव्यम्. क्रियापदं किं? क्रियापदं भवति। गजे गजे क्रियापदं भवति। क्रियापदं किं? भवति। भवति. किं न भवति? तत्र न इति अस्ति किल, अतः नकारं योजनीयं. किं न भवति? मौक्तिकं न भवति. मौक्तिकं कुत्र न भवति? कुत्र मौक्तिकं न भवति? गजे गजे मौक्तिकं न भवति। अस्तु. अग्रिमं. सज्जना न हि सर्वत्र तत्र भवन्ति। भवन्ति. अत्र किम् इति वक्तुं न शक्यते किल, बहुवचनमस्ति भवन्ति, अतः किं न भवन्ति, न किं न आगच्छति तत्र, किम् एकवचनमेव। कानि न सज्जनाः सज्जनः सज्जनाः पुल्लिङ्गः किल। Yeah. के न भवन्ति। के न भवन्ति। के न भवन्ति? सज्जनाः न भवन्ति। सज्जनाः न भवन्ति। सम्यक्. कुत्र न भवन्ति? सज्जनाः कुत्र न भवन्ति? सर्वत्र न भवन्ति। न हि अपि योजनीयं। तदनन्तरम् अग्रिमपादं चन्दनं वने वने न भवति। क्रियापदं भवति न भवति। वने न भवति। वने वने चन्दनं न किं न भवति? चन्दनं न भवति। चन्दनं न भवति। चन्दनं कुत्र न भवति? वने वने चन्दनं न भवति। एवम् अवगतम्? प्रश्नाः सन्ति वा तत्र? आं महोदय। अग्रिमम् अत्र क्रोधो वैवस्वतो राजा
तृष्णा वैतरणी नदी विद्या कामदुघा धेनुः संतोषं नंदनं वनम् पुनरेकवारं पठामः क्रोधो वैवस्वतो राजा तृष्णा वैतरणी नदी विद्या कामदुघा धेनुः संतोषं नंदनं वनम् सर्वे सम्यक् अवगतवन्तः वा? So Vaivasvata is the king's name. वैवस्वतः इति सूर्यः. So सूर्यस्य तापःमेव क्रोधः भविष्यति. विवस्वान् इति सूर्यः किल? वैवस्वतः सूर्यस्य पुत्रः. वैवस्वतः कः? लॉर्ड यम. पुत्रः कः? लॉर्ड यम. यमस्य समं भविष्यति क्रोधः. तृष्णा वैतरणी नदीं समां भविष्यति. वैतरणी यदा सदा जलं दास्यति तृष्णा कदापि न मुञ्चति. विद्या कामदुघा धेनुः यदा कामधेनुः सदा दास्यति विद्यामपि सदा दास्यति. विद्या कामधेनु इव विद्या दास्यति. संतोषं नंदनं वनम्. नंदनं वनं कदापि न समाप्यति. संतोषम् अपि यदि वयं सन्तुष्टाः यदि वयं सन्तुष्टाः तदा नन्दनं वनं मध्ये वसन्ति इति. तत्र एवमस्ति. क्रोधः वैवस्वतो राजा. वैवस्वतः इत्युक्ते विवस्वान् इति सूर्यः. सूर्यस्य पुत्रः वैवस्वतः यमधर्मराजा. क्रोधः अस्माकं क्रोधं किं करिष्यति? Anger destroys us. अस्माकं बहूनि कष्टान् दास्यति. अतः क्रोधः यमधर्मराज एव. तदनन्तरं तृष्णा वैतरणी नदी इव. वैतरणी नदी इत्युक्ते तत् नरकयातना इति वक्तुं शक्यते. Very very difficult to cross. बहु कष्टं. तादृशी भवति तृष्णा. अवर् ग्रीड्. आङ्ग्लभाषायां ग्रीड् इति उच्यन्ते किल? तत् कारणेन वयं तस्य तरितुं बहु क्लिष्टमस्ति. विद्या कामदुघा धेनुः. विद्या always gives, it keeps giving. कामधेनुः इव. संतोषं नंदनं वनं. नंदनं वनं कुत्र अस्ति? स्वर्गे. इन्द्रस्य वनं नंदन अमरावत्याम् इन्द्रस्य वनं यदस्ति तद् नन्दनवनम्. So contentment is like Nandanam vanam. अत्र क्रियापदं किमस्ति? भविष्यति.
समानं भविष्यति इति। क्रोधः वैवस्वतो राजा इव भवति भविष्यति। भवति इत्येव चिन्तयतु। प्रश्ननिर्माणं। कः भवति? क्रोधः भवति। क्रोधः कथं भवति? कथं? हाउ? कथं भवति? वैवस्वतो राजा इति भवति। राजा इव also you have to add. राजन्। क्रोधः वैवस्वतो राजा इव भवति। Mahoday, Eva, what is the meaning of Eva? Like. Like, okay, thank you. तदनन्तरं तृष्णा वैतरणी नदी, तत्रापि भवति। का भवति? तृष्णा भवति। तृष्णा भवति। किमर्थं का इति उपयोक्तव्यम् अत्र? अस्तु, स्त्रीलिंग। What is Krishna? Trishna is greed. Okay. The thirst. दाहं तत्र thirst इति, किन्तु अत्र desires. Desire. Correct. तृष्णा कथं भवति? वैतरणी नदी इव भवति। वैतरणी नदी इव भवति। अथवा कीदृशी भवति इति अपि प्रष्टुं शक्यते, किन्तु कीदृशी इति इदानीं भवन्तः न पठितवन्तः, अतः कथम् इति योजनीयम्। What is Vaitarani? Vaitarani is a nadi that is just before crossing over the soul crosses over to just before crossing over to Swarga or Naraka. Okay. It is very difficult to cross that nadi. So the soul actually suffers for whatever deeds it does. It undergoes in this birth while crossing that river. Okay. Vidya Kamadugha Dhenuhu Bhavati. What is Kamadugha? Kamam, whatever desires. Desire fulfilling. The Kamadhenu cow. Dohanam is milking. Milking of our desires. Kamadugha dhenuhu iva bhavati. Ka bhavati. Vidya bhavati. Vidya bhavati. Vidya katham bhavati? Kamadugha dhenuhu. Kamadugha. Kamadugha dhenuhu iva Eva. It's like Kamadhenu. It gives whatever we want. Yes. So Vidya सर्वधन प्रधानम् इत्यपि एकं सुभाषितम् अस्ति किल? विद्याधनं सर्वधनात् प्रधानम्. Vidya is very important. Santosham nandanam vanam. Tatra? If you are content, we can feel the happiness. We can feel like happy in heaven. Astu. तत्रापि क्रियापदं किमस्ति? भवति. किं भवति?
सन्तोषं सन्तोषं भवति सन्तोषं सन्तोषं कथं भवति नन्दनं वनं भवति नन्दनं वनम् इव भवति नन्दनं वनं न नन्दनं वनम् इव भवति इव is like लैक् अग्रिमं पश्यामः वा इदानीं केचन अभ्यासाः सन्ति क्रमेण गच्छामः अनुपमा महोदय वदतु आं महोदय बालिकः खादति बालिका खादति बालिका खादति अग्रिमः अमी बालिकाः बालिकाः खादन्ति अग्रिमः अग्रिमः कः गायत्री गायत्री महोदय वदतु दिव्या दिव्या अस्ति वा वदतु वदतु अहं खादामि गायत्री महोदय वयं खादामः वयं खादामः सम्यक् boy is reading a book बालकः पुस्तकं पठति बालकः पुस्तकं पठति सम्यक् हर्ष महोदय बालकाः पुस्तकं पठन्ति बालकाः पुस्तकं पठन्ति हीना महोदय अहं पुस्तकं पठामि सम्यक् अहं पुस्तकं पठामि कार्तिक महोदय वयं पुस्तकं पठामः कल्पना महोदय कल्पना महोदय अस्ति वा यस मैम सः ही इज रनिंग सः धावति माधवी महोदय they are running ते धावन्ति अग्रिमः कः अस्ति निर्मल निर्मल महोदय वदतु अहं धावति अहं धावामि अहं धावामि प्रिया वा अग्रिमं प्रीति वयं धावामः सम्यक् अग्रिमं प्रिया अत्र दोषः अस्ति अहं लिखामि अग्रिमः कः रमेश महोदय वा महोदय पुनः वदतु वयं लिखामः रीटा महोदय Can I try? बालक shall I read?
बालकः पिबति। पिबति। हाँ हाँ। अग्रिमः कः? राज महोदय अस्ति वा? बालकाः पिबामः। सो बालकाः पिबन्ति। बालकाः पिबन्ति। सुन्दरी महोदय वा? अहं कुत्र गच्छामि? अहं कुत्र गच्छामि? अग्रिमः कः अस्ति? सर्वेषाम् अभवत् वा? पुनः कः? अस्तु, अनुपमा महोदय वदतु। अनुपमा महोदये नास्ति वा? अमी महोदये? I'm here, ma'am. महोदय। अस्ति वा महोदय? वदतु वदतु। वयं कुत्र गच्छामि? वयं कुत्र गच्छामः? योगेश महोदय वदतु अग्रिमम्। अहं गृहे अस्मि। अहं गृहे अस्मि। अमी महोदय? महिला प्रातःकाले मन्दिरं गच्छामि। महिला प्रातःकाले मन्दिरं गच्छति। गच्छति। दिव्या? वयं पुस्तकं पठामि। वयं पुस्तकं पठामः। पठामः। वयं पुस्तकं पठामः। गायत्री महोदय? गायत्री महोदय अस्ति वा? हरप्रसाद महोदय भवान् वदतु। जालं जाता इति बालकाः अभ्यासं लिखामः। बालकाः अभ्यासं लिखन्ति। अस्तु, इदानीं वयं सर्वेषां वदामः एतत् कार्यं प्लीज़ डू दिस्, प्लीज़ राइट, प्लीज़ रीड एवं। तस्य भवत्याः अन्तर्जालस्य कोऽपि दोषः भवति इति मन्ये। अद्य किञ्चित् अनस्टेबल इति अस्ति। इदानीं श्रूयते वा? आम्, इदानीं श्रूयते। अस्तु। Can I ask a question? महोदय पृच्छतु। Is it शुद्धि करोतु or शुद्धं करोतु? शुद्धं करोतु इत्यपि वक्तुं शक्यते। ओके, थैंक यू। अत्र एतत्तु सर्वे जानन्ति एव। भवान् भवान् तस्य बहुवचनं भवन्तः, भवती इत्यस्य बहुवचनं भवत्यः, एतत् सर्वे जानन्ति किल। इदानीम् अहं कार्तिक महोदयं वदामि। महोदय भवान् श्रूयते वा? इदानीं श्रूयते वा? हरि ओम्।
महोदय श्रूयते वा? श्रूयते वा? इदानीं वयं सर्वे जानीमः किल, भवान् तस्य बहुवचनं भवन्तः, भवती इत्यस्य बहुवचनं भवत्यः इति। तत्र एकनिमिषम्, अस्तु, रेकार्डिङ्ग् स्थगितम् इति मया चिन्तितम्। अस्तु, इदानीम् अहं कार्तिक् महोदयं वदामि। महोदय, भवान् किञ्चित् पठतु पठतु इति वदामि। तत्र किं भवति? रिक्वेस्ट्। इदानीं वयं वदामः, भवान् एतत् पठतु, भवान् कार्यं करोतु, कृपया पृच्छतु, कृपया पश्यतु, एतत् सर्वं तत् आज्ञा अथवा प्रार्थना एतत् एवं भवति। भवान्, भवती, भवान् पठतु, भवती पठतु। भवन्तः, पुल्लिङ्गे भवन्तः, स्त्रीलिङ्गे भवत्यः। भवन्तः पठन्तु, भवत्यः वदन्तु, एवं भविष्यति। अत्र वाक्यनिर्माणं कर्तुं शक्यते वा? क्रमेण गच्छामः। हरप्रसाद् महोदय वदतु। भवान् धावतु, भवन्तः धावन्तु। सम्यक्। हर्ष महोदय। भवती गायतु, भवत्यः गायन्तु। सम्यक्। हिना महोदय। हिना महोदय अस्ति वा? कार्तिक महोदय। I will speak. भवान् स्मरतु, भवन्तः स्मरन्तु। कार्तिक महोदय। भवान् उपविशतु, भवन्तः उपविशन्तु, भवती उपविशतु, भवत्यः उपविशन्तु। सम्यक्। कल्पना महोदय। भवान् यच्छतु, भवन्तः यच्छन्तु। यच्छतु, भवन्तः यच्छन्तु। माधवी महोदय। माधवी महोदय। Sorry, I was talking on mute. भवती उत्तिष्ठतु, भवत्यः उत्तिष्ठन्तु। अग्रिमः निर्मल महोदय। भवान् खादतु, भवन्तः खादन्तु। प्रिया। प्रीति। प्रीति महोदय। भवान् पिबतु, भवन्तः पिबन्तु, भवती पिबतु, भवत्यः पिबन्तु। रीटा महोदय।
भवान् त्यजतु, भवन्तः त्यजन्तु, भवती त्यजतु, भवत्यः त्यजन्तु। रमेश महोदय प्रियाय भवान् प्रिया महोदय वदतु। भवान् प्रविशतु, भवन्तः प्रविशन्तु, भवती प्रविशतु, भवन्त्यः प्रविशन्तु। What is प्रविशतु meaning? Enter. Okay. And prarthana rupani means, is it a request? Request. Okay. Request or order also. Sometimes we tell kids in a strong tone. That time also we use bhavan karotu. Evam vaktum shakyate. Okay. What is yachatu means to give? Give. Okay. Thanks. Pravishatu means? Enter. Griha pravesham. Yeah. Enter. Yeah. Okay. वदामि महोदय। वदतु महोदय। भवान् क्रीडतु, भवन्तः क्रीडन्तु, भवती क्रीडतु, भवत्यः क्रीडन्तु। राज महोदय वा? भवान् नमतु, भवन्तः नमन्तु, भवती नमतु, भवत्यः नमन्तु। सुंदरी महोदय। भवान् रचयतु, भवन्ती रचयन्तु। भवन्ती इति न, भवान्। भवन्तः रचयन्तु, भवती रचयतु, भवत्यः रचयन्तु। अनुपमा। भवान् सूचयतु, भवन्तः सूचयन्तु, भवती सूचयतु, भवत्यः सूचयन्तु। अमी महोदय। योगेश। योगेश महोदय वदतु वदतु। भवान् वहतु, भवन्तः वहन्तु, भवती वहतु, भवत्याः वहन्तु। भवत्यः वहन्तु। धन्यवाद। अमी महोदय। I apologize for all the background sound if you guys are going to hear it. भवतः आह्वयतु, भवतः इति नास्ति, भवान्। भवान् आह्वयतु, भवन्तः आह्वयन्तु, आह्वयतु, भवन्त्यः आह्वयन्तु। भवत्यः आह्वयन्तु। दिव्या। दिव्या अस्ति वा? दिव्या महोदय अस्ति वा? दिव्या। गायत्री महोदय। भवान् नयतु, भवन्तः नयन्तु,
भवती नयतु भवत्याः नयन्तु नयन्तु गायत्री महोदये भवान् आनयतु भवन्तः आनयन्तु भवती आनयतु भवत्यः आनयन्तु अस्तु इदानीं तत् भवन्तः वार्तालापम् अभ्यासं कृतवन्तः वा? महोदय खनतु खनतु means खननम is digging. May I pardon? Khanatu means what? Digging. Okay. कार्तिक महोदय एक प्रश्नः अस्ति आज्ञापदं यदा उपयुज्यते तत्र त्वं पदस्य उपयोगं साधु वा असाधु वा? त्वमपि कर्तुं शक्यते। इदानीं वयं त्वम् इति न स्वीकृतवन्तः किल? अतः भवान् भवति एव। परन्तु तत् साधु एव। किन्तु तत्र त्वं तत्र एतद् न आगच्छति। भवान् भवति इत्यत्र तत् प्रथमपुरुष एकवचनं बहुवचनम् अस्ति किल? त्वम् इत्यत्र मध्यमपुरुषः। तद् मध्यमपुरुषः वयम् इदानीं न स्वीकृतवन्तः। अन्यत् समये कुर्मः तत्। धन्यवादः। अस्तु वार्तालापं करणीयं किल अद्य? आं महोदय सिद्धमेव। हरप्रसाद महोदय I thought you skipped us. किमर्थं? Haraprasad Mahoday has a very interesting role today. Yes. एवं वा? Saha Dulha, what is that called? वरः भविष्यति। वरः एकः वरः एकमेव वरः। सम्यक् अस्तु। योग्य मोस्ट एलिजिबल बैचलर किल? एवं वा? We don't know. अस्तु महोदय प्रारम्भं कुर्वन्तु। लज्जाम् अनुभवति। के सन्ति महोदयेन सह? पूर्वपीठिकां दास्यामि वा अथवा? ददातु। Okay. Shall I start? एकनिमिषं हरप्रसाद महोदय। कार्तिक महोदय पूर्वपीठिकां दास्यति, तदनन्तरं भवान् प्रारम्भं करोतु। Okay. तत्र इदानीम् एकं पञ्चतन्त्रकथां शृणुमः। पञ्चतन्त्रकथां मूलतः विष्णुशर्मः रचयति। किञ्चित् सरलभाषायां श्रीनिवासमहोदयः कृतवान्। तदपि वयं सर्वे मिलित्वा किञ्चित् नूतन सरलभाषायां कृतवन्तः। एवं वा? सम्यक् सम्यक्। It's a double distilled, double filtered पंचतंत्र कथा। सम्यक्, सरलभाषा। कथायाः शीर्षकः I forget the name. I forget who. I forget the title. What was the title? Really, there is no title. It is.
Yeah. He's in the book. Priya will give you the name. अस्तु महोदय, प्रारम्भं करोतु। शीर्षिकां तदनन्तरं पश्यामः। एकस्मिन् काले I mean क्षम्यतां, प्राचीनकाले याज्ञवल्क्य महर्षिः बहु प्रसिद्धा महर्षिः आसीत्। सः वाल्मीकि विश्वामित्र महर्षि समानम् इति सर्वे मन्यन्ते। याज्ञवल्क्यः उपनिषदर्षिः एव संबोधयन्ति जनाः। सः एकस्मिन् दिने गङ्गातीरे आसीत्। गङ्गातीरे सः दृष्टवान् मूषिका श्येनस्य मुखात् पतिता। तत् दृष्ट्वा किं भविष्यति इति पश्यामः। मन्य टाइटल बलवान् कः मूषिका पतितम्। पात्रपरिचयः हर्षा महोदये वाल्मीकि याज्ञवल्क्य महर्षेः पात्रम् अभिनयति। अस्तु, मूषिका किं भविष्यति अग्रे पश्यामः। हीना महोदय कन्या भविष्यति, परन्तु कन्या कदा आगतवती, किम् आगच्छति, कथम् आगतवती पश्यामः। तत्सर्वं पश्यामः। अस्तु, हर्षा महोदय शुरू करोतु। अहो अत्र मूषिका कुतः पतिता, तां मम आश्रमम् आनयमि। तत्र मन्त्रेः बलेः सह कन्यकां परिवर्तयामि। तदनन्तरम् 18 वर्षजाता। पुत्री भवती किं सूर्यं परिनेशयति वा? तस्य तापं बहु अधिकम् अस्ति, अतः अन्य कोऽपि उत्तमं वरं सूचयतु। ओके। अहो सूर्य भगवान्, भवतः अपेक्षया उत्तमः वरः कः? सूर्यः वदति, मेघः माम् आच्छादयति, सः मम अपेक्षया बलवान् योग्यः च अपि। पुत्री भवती मेघं परिनेशयति वा? अन्य को एतस्य वर्णः कृष्णः, एतस्य वर्णः कृष्णः, अतः एषः मास्तु, अतः अन्य कोऽपि उत्तमं वरं सूचयतु। हे मेघ, भवतः अपेक्षया उत्तमः वरः कः? मेघः वदति, वायुः मां सहस्रभागं विभज्यति, विभागं करोति, अतः वायुः एव मम अपेक्षया बलवान् योग्यः च अपि। पुत्री भवती वायुं परिनेशयति वा? मास्तु, अन्य इतोपि बलवान् अस्ति वा? हे वायु, भवतः अपेक्षया उत्तमः वरः कः? अहं पर्वतं कम्पयितुं
न शक्नोमि अतः पर्वतः एव बलवान्। पुत्री पर्वतः यद्यपि अहं बलवान् तथापि मूषकः मम शरीरे बिलं करोति, अतः मूषिका पुत्री मूषिकः परिनेशयति। सुलग्ना सावधाना सुमूर्ता सावधाना। अन्तिम भागं पुनरेकवारं करणीयं तद्। पुत्री यथा मूषिक पर्वतस्य अनन्तरम् एकवारं पुनरेकवारम् अत्र अन्तर्जालं गतवान्। पुत्री मूषिकाः परिनेशयति वा? आम् आम्, एषः मम योग्यवरः, एषः मम योग्यवरः। आम् आम्। अस्तु, अहं भवती पुनः मन्त्रेः बलेः सह मूषिकां परिवर्तयामि। सम्यक् समाप्तम्। हरप्रसाद महोदय सुलक्षण सावधान करोतु। Thanks to Mr. Karthik and Preeti Mahoday. Yeah, they have helped us a lot. They have helped us for a lot. helping us. Yeah. Right. To make it very simple for us. सम्यक् अस्ति भगिनी, सम्यक् अस्ति हरिप्रसाद महोदय। अस्तु, अग्रिमकक्ष्यायां कार्तिक महोदयः, कल्पना महोदये, माधवी महोदये। अस्तु। इदानीं अग्रे गच्छामः वा? एतदभवत्। एतद् तत्र विशेषरूपाणि सन्ति। तत्र आज्ञार्थे करोतु, भवान् करोतु, भवती करोतु, भवन्तः कुर्वन्तु, भवत्यः कुर्वन्तु। एवमेव शृणोतु, ददातु, एतत् सर्वं द्रष्टुं शक्यते अनन्तरम्। इदानीं यदि तर्हि यदि गृहकार्यम् अस्ति तर्हि बालकः पठति। If there is homework, then the boy reads. यदि लेखनी अस्ति तर्हि बालिका लिखति। If there is a pencil, then the girl writes. यदि भोजनं महोदय लेखनी is the pen. Pen, Ankani. Pencil. Ankani is pencil. Yeah, you written लेखनी. यदि भोजनम् अस्ति तर्हि अहं खादामि। If there is food, then I eat. एवमेव भवन्तः एकैकं वाक्यं कर्तुं शक्यते वा, वक्तुं शक्यते वा? आम् महोदय। कः प्रारम्भं करोति? हरप्रसादः।
Can I get the screen, please? तद्वाक्यं नास्ति भवतः Anything else? स्ववाक्यम्. Okay. यदि शक्तिः अस्ति तर्हि व्यायामं करोमि. सम्यक्. हाँ, हर्षा महोदय. ओके. यदि फलम् अस्ति तर्हि बालकः खादति. हाँ, हीना महोदय. यदि आपणम् अस्ति तर्हि भवान् क्रीणति. तर्हि भवान् क्रीणति. कार्तिक महोदय. यदि पर्जन्यति तर्हि मयूराः नृत्यन्ति. सम्यक्. पुनरेकवारं वदतु. यदि पर्जन्यः भविष्यति तर्हि मयूराः नृत्यन्ति. सम्यक् सम्यक्. कल्पना महोदय. यदि पाञ्चालिका अस्ति तर्हि शिशून् क्रीडन्ति. शिशुः क्रीडति. माधवी महोदय. यदि भक्ति अस्ति तर्हि भक्ताः भजन्ति. निर्मल महोदय. यदि विद्यालयम् अस्ति तर्हि विद्यालयः अस्ति तर्हि बालकाः गच्छन्ति. बालकाः विद्यालयं गच्छन्ति. प्रिया महोदय. प्रीति. यदि मम पुत्री गृहे अस्ति तर्हि मम कार्यः अधिकः भवति. सम्यक्. प्रिया महोदय. यदि विद्युत् दीपः अस्ति तर्हि अहं पठामि. पाठं पठामि. रीटा महोदय. यदि ग्रन्थालयः समीपे अस्ति तर्हि अहं पुस्तकं पठामि. तर्हि अहं गच्छामि. तर्हि अहं समीपे अस्ति. शीघ्र के लिए कैसे यूज करें? शीघ्रं गच्छामि. तर्हि अहं शीघ्रं गच्छामि. सम्यक्. रमेश महोदय. यदि अन्तर्जालं सम्यक् अस्ति तर्हि कक्षा प्रचलति. कक्षापि सम्यक् प्रचलति. राज महोदय. यदि क्षुद्यते भवति तर्हि भोजनं करोमि. सुन्दरी महोदय. यदि संस्कृतज्ञानम् अस्ति तर्हि अहं शास्त्रं पठामि. वेरी नाइस. योगेश महोदय. यदि पर्जन्यम् अस्ति बालकं न विद्यालये न गच्छति. बालकः विद्यालयं न गच्छति. अनुपमा. यदि शाकः अस्ति तर्हि जननी पचति. शाकम् इति वक्तव्यं किल. शाकानि. अमी महोदय. यदि शिशुः अस्ति
माता अस्ति। दिव्या महोदय। यदि पाचिकाः अस्ति तर्हि पाचिकाः पचति। यदि पाचिकाः सन्ति, पाचिकाः, यु आर् सेयिङ्ग् पाचिकाः, नो? यदि पाचिकाः भवन्ति तर्हि तर्हि पाचिकाः पचन्ति। पाकं पचन्ति, रोटिकां पचन्ति, अन्नं पचन्ति, whatever you want to say. इदानीम् अन्यत् एकं कार्यं कुर्मः वा? पुनरेकवारम् अत्र एतस्य किं कुत्र कति कदा तद् उपयुज्य वाक्यनिर्माणं कुर्मः। कः? हरप्रसाद महोदय, भवान् आरम्भं करोतु। गायत्री वा? अस्तु महोदय, आरम्भं करोतु। From where I shall start? भवत्याः इच्छा। Okay. भवान् कुत्र वसति? Then जननी कति रोटिका कदा पचति? पुस्तकानि कुत्र सन्ति? Then ते कदा क्रीडन्ति? कति महिलाः नृत्यन्ति? Then गायकाः कति गीतां गायन्ति? गीताः गायन्ति। Then बालिकाः कुत्र गच्छन्ति? I think I finished it all, no? हरप्रसाद महोदय। कः नापितः अस्ति? न एवं करोतु महोदय। सः कः? सः एवं। ओके। सः कः? सः नापितः। एषा का? न एवं न महोदय। तस्याः, भवान् सः कः इति उक्तवान् किल, तस्याः एव, तस्य उपरि एव प्रश्नः निर्माणं करोतु। सः नापितः, सः किं करोति? सः नापितः वा? एवं। सः नापितः। Then I'm using the next word, Esha. No, don't go to that. Atra eva. Atra prashnaः सन्ति किल? तत्र एव. Okay. सः नापितः किं करोति?
नापितः नापितः पाचकः वा नापितः कति कति वादने नापितः कति वादने अथवा कति कति फलानि खादति ओके नापितः कदा आपणं गच्छति गच्छति नापितस्य आपणं कुत्र अस्ति नापितः कुत्र गच्छति एवं इदानीं तस्य एतत् सर्वं न पठितवन्तः किल अतः सरलरीत्या वक्तुं प्रयत्नं कुर्वन्तु हर्षा महोदये सा का सा महिला आम महिला वा सा महिला वा सा महिला वा महिला किं करोति महिला रोटिका करोति रोटिकां पचति रोटिकां पचति महिला कति रोटिका पचति महिला कदा रोटिका पचति महिला कुत्र रोटिका पचति तत्र समाधानं न दास्यति समाधान ओके महिला किं रोटिका पचति किं करोति महिला रोटिकां पचति तदा भवति महिला रोटिकां पचति महिला 8 रोटिका पचति महिला सायंकाले रोटिका पचति महिला अन्यत्र रोटिका पचति अन्यत्र रोटिकां पचति सम्यक् हीना महोदय the word samadhanam and uttaram are the same okay धन्यवादः हीना महोदय मर्कटः किं खादति मर्कटं फलं खादति मर्कटः फलं खादति वानरसेना किं निर्माति वानरसेना सेतुं निर्माति नौकाः कुत्र तरति नौकाः तरन्ति नौकाः जले नद्यां तरन्ति गजः किं क्षिपति गजः जलं क्षिपति कार्यकरः कदा कार्यालयम् आगच्छति कार्यकरः 8 वादने कार्यालयम् आगच्छति पाकगृहे कति स्थालिका सन्ति पाकगृहे 10 स्थालिकाः सन्ति भवन्तः रामायणं कदा शृणुतः कदा स्मरन्ति शृणुतः भवन्तः 8 वादने रामायणं शृणुतः भवन्तः शृण्वन्ति अच्छा भवान् शृणोति भवन्तः शृण्वन्ति अच्छा कुञ्चिकाः कुत्र अस्ति
कुञ्चिकाः द्वारे अस्ति। कुञ्चिकाः सन्ति। कुञ्चिकाः कुत्र सन्ति? कुञ्चिकाः द्वारे सन्ति। वयं कदा मञ्चे नृत्यामः? वयं 8 वादने मञ्चे नृत्यामः। अस्तु, कार्तिक महोदय। सः कः? सः सूर्यः। श्रूयते वा? श्रूयते महोदय। अस्तु। सः आदित्यः वा? आम्, सः एक आदित्यः। सः किं करोति? सः तापं प्रकाशं च ददाति। कति आदित्याः सन्ति? 12 आदित्याः सन्ति। सूर्यः कदा उदयते? सूर्यः प्रातःकाले उदयति। कुत्र उदयति? पूर्वदिशि सूर्यः उदयति। सम्यक् सम्यक्। कल्पना महोदय। सः कः? सः छात्रा। Screen is not sharing at this point. तद् आवश्यकं वा? इदानीं सम्यक् सर्वे सम्यक् जानन्ति इति अहं चिन्तयामि। सः कः? सः छात्रा। सः किं? छात्रा किं करोति? छात्रा विद्यालये गच्छति। विद्यालयं गच्छति। म्यूट् मध्ये अस्ति। सॉरी। सः किं करोति? छात्राः पाठं पठति। छात्रा कति विषयं पठति? छात्राः 5 विषयं पठति। कति विषयाः पठति। छात्रा 5 विषयाः पठति। छात्रा कदा विद्यालयं गच्छति? छात्रा प्रातःकाले विद्यालयं गच्छति। विद्यालयं कुत्र अस्ति? विद्यालयं तत्र अस्ति। अग्रिमा माधवी महोदय। सः कः? सः मयूरः। मयूरः किं करोति? मयूरः उद्यानवने नृत्यति। मयूरः कदा नृत्यति? मयूरः वर्षकाले नृत्यति। वर्षाकाले नृत्यति। बालकः कति चित्राणि पश्यति? बालकः 10 चित्राणि पश्यति। Did I forget anything? कुत्र मयूरः कुत्र नृत्यति? मयूरः उद्यानवने नृत्यति। सम्यक्। निर्मल महोदय। का संस्कृतं पाठाति? आचार्य संस्कृतं पाठयति। आचार्य संस्कृतं पाठयति। आचार्य सम्यक् संस्कृतं पाठयति वा? आम्, आचार्य सम्यक् संस्कृतं पाठयति। आचार्य किं विषयं पाठयति? आचार्य संस्कृतं पाठयति। आचार्य कति गृहकार्याणि ददाति? आचार्य बहु गृहकार्याणि ददाति। बहु गृहकार्याणि ददाति। आचार्य कदा पाठयति? आचार्य प्रातःकाले पाठयति। आचार्य कुत्र पाठयति? आचार्य अन्तर्जाले पाठयति। सम्यक् सम्यक्, बहु सम्यक्। प्रीति महोदय।
सा का सा मम पुत्री भवत्याः एकमेव पुत्री वा एका एव एका एव पुत्री वा आम् मम एका एव पुत्री सा किं करोति सा विद्यालयं गच्छति तस्याः कति मित्राणि सन्ति तस्याः 5 मित्राणि सन्ति सा कदा निद्राति निद्राति वा निद्राति सा कदा निद्राति सा 11 वादने एव निद्राति आमाम् सा कुत्र वसति इदानीं गृहे एव वसति सम्यक् हाँ प्रिया महोदय सा कः सा बालिका बालिका किं पठति बालिका संस्कृतं पठति कति पुस्तकानि सन्ति पुस्तकानि 11 पुस्तकानि स्यूते सन्ति भवान् कदा उपविशति भवान् प्रातःकाले उपविशति कमलानि कुत्र सन्ति कमलानि तडागे सन्ति तडागे सन्ति रीटा महोदय सा महिला सा कः सा नर्तकी सा नर्तकी सा किं करोति सा नृत्यं करोति सा कुत्र गच्छति सा नाट्यशालायां गच्छति तत्र कति नर्तकीः सन्ति नर्तक्यः तत्र कति नर्तक्यः सन्ति तत्र 8 नर्तक्यः सन्ति कदा नर्तकी कदा नाट्यशालां गच्छति नर्तकी सायंकाले नाट्यशालां गच्छति सम्यक् रमेश महोदय धन्यवादः सः कः सः नर्तकः सा का सा नर्तका नर्तिका नर्तकी धन्यवादः तत् किं तत् फलं लेखनी मषि अस्ति वा लेखन्यां मषि अस्ति वा लेखन्यां मषि अस्ति बालकः किं पठति बालकः ग्रन्थं पठति पेटिकां कति कन्दुकानि सन्ति पेटिकायां कति कन्दुकानि सन्ति पेटिकायां 5 कन्दुकानि सन्ति पाचकः कदा पचति पाचकः प्रातःकाले पचति वायुः
कुत्र अस्ति वायुः सर्वत्र अस्ति पर्याप्तं राज महोदय वा राज महोदय नास्ति इति मन्ये सुन्दरी महोदय सा का सा बालिका सा युवती वा न सा न युवती सा बालिका बालिका किं करोति बालिका विद्यालये कार्यं करोति बालिका विद्यालयं विद्यालयं कुत्र अस्ति विद्यालयं नगरे अस्ति विद्यालये कति छात्राः सन्ति विद्यालये 10 छात्राणि सन्ति छात्राः सन्ति छात्राः कदा विद्यालयं गच्छन्ति छात्राः प्रातःकाले विद्यालयं गच्छन्ति योगेश महोदय सः कः सः सैनिकः सैनिक अस्ति वा आम् सैनिक अस्ति सैनिक किं करोति सैनिकः रक्षति कति सैनिकाः सन्ति बहवः सैनिकाः सन्ति सैनिकाः कदा रक्षन्ति सैनिकाः सर्वदा रक्षन्ति सैनिकाः कुत्र सन्ति सैनिकाः सर्वत्र सन्ति सम्यक् अस्ति महोदय किन्तु तत्र सैनिकः वा सैनिकाः वा तद् स्पष्टं नास्ति तदनन्तरं सैनिकः इति उच्यते चेत् सैनिकः अस्ति इति सैनिकाः इति अस्ति चेत् सैनिकाः सन्ति तत्र स्पष्टता किञ्चित् स्पष्टता अभ्यासं करणीयम् धन्यवादः महोदय अस्तु इदानीं समयः अपि अभवत् इति मन्ये अद्य अन्तर्जालस्य कारणेन किञ्चित् क्लेशः अभवत् अग्रिमकक्षायां सम्यक् करिष्यामः तावत्पर्यन्तं सम्यक् पठन्तु सम्यक् वक्तुम् अभ्यासं कुर्वन्तु अस्तु ॐ सर्वे भवन्तु सुखिनः सर्वे सन्तु निरामयाः सर्वे भद्राणि पश्यन्तु मा कश्चित् दुःखभाग् भवेत् ॐ शान्ति शान्ति शान्तिः हरिः ओम् धन्यवादः